Hare Krishna. Now we will learn the 11th song of from Dwadasha Stotras by Shripad Madhvacharya. Samita is there with me. We can start now. Udirna Majaram. Udirna Majaram, Udirna Majaram, Udirna Majaram, Divyam. Divyam, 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 Amritasyandya. Amritasyandya, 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 Dishituhu. Dishituhu, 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 Anandasya. Anandasya, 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 Padam Vande. Padam Vande, Padam Vande, Padam Vande, Brahmendradi. Brahmendryabdi, Brahmendryabhi, Brahmendryabhi, Vanditam. Vanditam, Vanditam, Vanditam. Udirna Majaram Divyam. Udina Majaram Divyam, Amritasyandya Dishituhu. Amritasyandya Dishituhu, Anandasya Padam Vande. Anandasya Padam Vande, Brahmendradi Abhivanditam. Brahmendryadi Abhivanditam, Udina Majaram Divyam. Amritasyandya Dishituhu. Anandasya Padam Vande. Brahmendrabhi Abhivanditam. Udina Majaram Divyam, Amritasyandya Dishituhu, Anandasya Padam Vande, Brahmendradi Abhivanditam. Sarvaveda. Sarvaveda, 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 Padodgitam. Padodgitam, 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 Indiradharam. Indiradharam, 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 Uttamam, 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 Anandasya. Anandasya, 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 Padam Vande. Padam Vande, Padam Vande, Padam Vande, Brahmendradyabhi. Brahmendradi Abhi, Brahmendradi Brahmendradi Abhi, Vanditam. Vanditam, Vanditam, Vanditam. Sarvaveda Padodgitam. Sarvaveda Padodgitam, Indiradharamuttamam. Indiradharamuttamam, Anandasya Padam Vande. Anandasya Padam Vande, Brahmendradi Abhivanditam. Brahmendradi Abhivanditam. Sarvaveda Padodgitam. Indiradharamuttamam. Anandasya Padam Vande. Brahmendradi Abhivanditam. Sarvaveda Padodgitam, Indiradharamuttamam, Anandasya Padam Vande, Brahmendradi Abhivanditam. Sarvadevadi. Sarvadevadi, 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 Devasya. Devasya, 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 Vidharita. Vidarita, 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 Mahattamaha. Mahattamaha, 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 Sarvadevadi Devasya. Sarvadevadi Devasya, Vidharita Mahattamaha. Vidarita Mahattamaha, Sarvadevadi Devasya. Vidharita Mahattamaha. Sarvadevadi Devasya. Vidharita Mahattamaha. Anandasya Padam Vande. Brahmendradi Abhivanditam. Sarvadevadi Devasya, Vidarita Mahattamaha, Sarvadevadi Devasya,
विदारितमहत्तमः आनन्दस्य पदं वन्दे ब्रह्मेन्द्रादि अभिवन्दितम् उदार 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 मादरान् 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 नित्यं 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 नित्यम् अनिन्द्यं अनिन्द्यम् अनिन्द्यम् अनिन्द्यं सुन्दरीपते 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 उदारमादरान् नित्यम् उदारमादरान् नित्यम् अनिन्द्यं सुन्दरीपते अनिन्द्यं सुन्दरीपते उदारमादरान् नित्यम् अनिन्द्यं सुन्दरीपते आनन्दस्य पदं वन्दे ब्रह्मेन्द्राद्यभिवन्दितम् उदारमादरान् नित्यम् अनिन्द्यं सुन्दरीपते आनन्दस्य पदं वन्दे ब्रह्मेन्द्रादि अभिवन्दितम् इन्दीवरोधर इन्दीवरोदर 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 निभं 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 सुपूर्णं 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 वादिमोहनं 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 वादिमोहनम् इन्दीवरोधर निभं इन्दीवरोदरनिभं सुपूर्णं वादिमोहनम् सुपूर्णं वादिमोहनम् इन्दीवरोधरं निभं सुपूर्णं वादिमोहनम् आनन्दस्य पदं वन्दे ब्रह्मेन्द्राद्यभिवन्दितम् इन्दीवरोदरनिभं सुपूर्णं वादिमोहनम् आनन्दस्य पदं वन्दे ब्रह्मेन्द्रादि अभिवन्दितम् दात्र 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 सर्वा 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 मरैश्वर्या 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 सर्वामरैश्वर्या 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 विमुक्त्यादे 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 रहोवरम् रहोवरं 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 दातृ सर्वामरैश्वर्या दात्र सर्वामरैश्वर्या विमुक्त्यादे रहोवरम् विमुक्त्यादे रहोवरं दातृ सर्वामरैश्वर्या विमुक्त्यादे रहोवरम् आनन्दस्य पदं वन्दे आनन्दस्य पदं वन्दे ब्रह्मेन्द्राभिवन्दितम् ब्रह्मेन्द्राद्यभिवन्दितम् दात्र सर्वामरैश्वर्या विमुक्त्यादेरहोवरम् आनन्दस्य पदं वन्दे आनन्दस्य पदं वन्दे ब्रह्मेन्द्रादि अभिवन्दितम् ब्रह्मेन्द्रादि अभिवन्दितम् दूरतरं दूरादूरतरं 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 यत्तु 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 तदेवान्तिक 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 मन्तिकात् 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 दूरतरं यत्तु दूरादूरतरं यत्तु तदेवान्तिकमन्तिकात् तदेवान्तिकमन्तिकात् दूरतरं यत्तु तदेवान्तिकमन्तिकात् दूरतरं यत्तु तदेवान्तिकमन्तिकात् आनन्दस्य पदं वन्दे ब्रह्मेन्द्राद्यभिवन्दितम् दूरादूरतरं यत्तु
तदेवान्तिकमन्तिकात् दूरादूरतरं यत्तु तदेवान्तिकमन्तिकात् आनन्दस्य पदं वन्दे ब्रह्मेन्द्रादि अभिवन्दितम्। पूर्ण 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 सर्वगुणै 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 कारणं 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 कारणम् अनाद्यन्तम् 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 अनाद्यन्तं सुरेशितुः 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 पूर्ण सर्वैर्गुणैकार्णम् पूर्ण सर्वगुणैकार्णम् अनाद्यन्तं सुरेशितुः अनाद्यन्तं सुरेशितुः पूर्ण सर्वैर्गुणैकार्णम् अनाद्यन्तं सुरेशितुः आनन्दस्य पदं वन्दे ब्रह्मेन्द्राद्याभिवन्दितम्। पूर्ण सर्वगुणैकार्णम् अनाद्यन्तं सुरेशितुः आनन्दस्य पदं वन्दे ब्रह्मेन्द्रादि अभिवन्दितम्। आनन्दतीर्थ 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 मुनिना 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 हरेरानन्द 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 रूपिणा रूपिणः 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 कृतं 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 स्तोत्रं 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 स्तोत्रम् इदं पुण्यं इदं पुण्यम् इदं पुण्यम् इदं पुण्यं पठन् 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 आनन्दमाप्नुयात् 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 आनन्दमाप्नुयात्। आनन्दतीर्थमुनिना आनन्दतीर्थमुनिना हरेरानन्दरूपिणः हरेरानन्दरूपिणः कृतं स्तोत्रमिदं पुण्यं कृतं स्तोत्रमिदं पुण्यं पठन्तानन्दमाप्नुयात् पठन्नानन्दमाप्नुयात्। आनन्दतीर्थमुनिनः हरेरानन्दरूपिणः कृतं स्तोत्रमिदं पुण्यं पठन्नानन्दमाप्नुयात्। आनन्दतीर्थमुनिना हरेरानन्दरूपिणा कृतं स्तोत्रमिदं पुण्यं पठन्नानन्दमाप्नुयात्।